26th shloka. Words first. Kada कदा वा वा त्वां त्वां दृष्ट्वा दृष्ट्वा गिरीश गिरीश तव तव भव्याङ्घ्रियुगलम्। भव्याङ्घ्रियुगलम्। Full line. कदा वा त्वां दृष्ट्वा कॉमा गिरीश तव भव्याङ्घ्रियुगलम्। कदा वा त्वां दृष्ट्वा गिरीश तव भव्याङ्घ्रियुगलम्। गृहीत्वा गृहीत्वा हस्ताभ्यां हस्ताभ्यां शिरसि शिरसि नयने नयने वक्षसि वक्षसि वहन्। वहन्। Full line. गृहीत्वा हस्ताभ्यां कॉमा शिरसि नयने वक्षसि वहन्। गृहीत्वा हस्ताभ्यां शिरसि नयने वक्षसि वहन्। समाश्लिष्याघ्राय समाश्लिष्याघ्राय स्फुटजलज स्फुटजलज गन्धान् गन्धान् स्फुटजलज गन्धान् स्फुटजलज गन्धान् परिमलान्। परिमलान्। Full line. समाश्लिष्याघ्राय कॉमा स्फुटजलज गन्धान् परिमलान्। समाश्लिष्याघ्राय स्फुटजलज गन्धान् परिमलान्। अलभ्यां अलभ्यां ब्रह्माद्यैः ब्रह्माद्यैः मुदम् मुदम् अनुभविष्यामि अनुभविष्यामि हृदये। हृदये। Full line. अलभ्यां ब्रह्माद्यैः कॉमा मुदम् अनुभविष्यामि हृदये। अलभ्यां ब्रह्माद्यैः मुदम् अनुभविष्यामि हृदये। कदा वा त्वां दृष्ट्वा कदा वा त्वां दृष्ट्वा गिरीश तव भव्याङ्घ्रियुगलम्। गिरीश तव भव्याङ्घ्रियुगलम्। गृहीत्वा हस्ताभ्यां गृहीत्वा हस्ताभ्यां शिरसि नयने वक्षसि वहन्। शिरसि नयने वक्षसि वहन्। समाश्लिष्याघ्राय समाश्लिष्याघ्राय स्फुटजलजगन्धान् परिमलान्। स्फुटजलजगन्धान् परिमलान्। अलभ्यां ब्रह्माद्यैः अलभ्यां ब्रह्माद्यैः मुदम् अनुभविष्यामि हृदये। मुदम् अनुभविष्यामि हृदये। Full shloka. कदा वा त्वां दृष्ट्वा गिरीश तव भव्याङ्घ्रियुगलम्। गृहीत्वा हस्ताभ्यां शिरसि नयने वक्षसि वहन्। समाश्लिष्याघ्राय स्फुटजलजगन्धान् परिमलान्। अलभ्यां ब्रह्माद्यैः मुदम् अनुभविष्यामि हृदये। 27th shloka. First words. करस्थे करस्थे हेमाद्रौ हेमाद्रौ गिरीश निकटस्थे गिरीश निकटस्थे धनपतौ। धनपतौ। Full line. करस्थे हेमाद्रौ कॉमा गिरीश निकटस्थे धनपतौ। करस्थे हेमाद्रौ गिरीश निकटस्थे धनपतौ। गृहस्थे गृहस्थे स्वर्भुजामर स्वर्भुजामर सुरभि सुरभि चिन्तामणिगणे। चिन्तामणिगणे। We will join. स्वर्भूजामरसुरभिचिन्तामणिगणे। स्वर्भूजामरसुरभिचिन्तामणिगणे। Full line, no comma here. गृहस्थे स्वर्भूजामरसुरभिचिन्तामणिगणे। गृहस्थे स्वर्भूजामरसुरभिचिन्तामणिगणे। शिरस्थे। शिरस्थे। शीतांशौ। शीतांशौ। चरणयुगलस्थे। चरणयुगलस्थे। अखिलशुभे। अखिलशुभे। Full line. शिरस्थे शीतांशौ कॉमा चरणयुगलस्थे अखिलशुभे। शिरस्थे शीतांशौ चरणयुगलस्थे अखिलशुभे। कमर्थं। कमर्थं। दास्येऽहं। दास्येऽहं। भवतु। भवतु। भवदर्थं। भवदर्थं। मम मनः। मम मनः। Full line. कमर्थं दास्येऽहं कॉमा भवतु भवदर्थं मम मनः। कमर्थं दास्येऽहं भवतु भवदर्थं मम मनः। With tune. करस्थे हेमाद्रौ। करस्थे हेमाद्रौ। गिरिशनिकटस्थे धनपतौ। गिरिशनिकटस्थे धनपतौ। गृहस्थे स्वर्भूजामरसुरभिचिन्तामणिगणे। गृहस्थे स्वर्भूजामरसुरभिचिन्तामणिगणे। शिरस्थे शीतांशौ। शिरस्थे शीतांशौ। चरणयुगलस्थे अखिलशुभे। चरणयुगलस्थे अखिलशुभे। कमर्थं दास्येऽहं। कमर्थं दास्येऽहं। भवतु भवदर्थं मम मनः। भवतु भवदर्थं मम मनः। Full shloka. करस्थे हेमाद्रौ गिरिशनिकटस्थे धनपतौ। गृहस्थे स्वर्भूजामरसुरभिचिन्तामणिगणे। शिरस्थे शीतांशौ चरणयुगलस्थे अखिलशुभे। कमर्थं दास्येऽहं भवतु भवदर्थं मम मनः। 28 श्लोक। सारूप्यं। सारूप्यं। तव पूजने। तव पूजने। शिव। शिव। महादेवेति। महादेवेति। संकीर्तने। संकीर्तने। Full line, no comma here. सारूप्यं तव पूजने शिव महादेवेति संकीर्तने। सारूप्यं तव पूजने शिव महादेवेति संकीर्तने। सामीप्यं। सामीप्यं। शिवभक्तिधुर्य। शिवभक्तिधुर्य। जनता। जनता। सांगत्य। सांगत्य। संभाषणे। संभाषणे। We will join. शिवभक्तिधुर्य जनता सांगत्य संभाषणे। शिवभक्तिधुर्य जनता सांगत्य संभाषणे। Full line, no comma here. सामीप्यं शिवभक्तिधुर्य जनता सांगत्य संभाषणे। सामीप्यं शिवभक्तिधुर्य जनता सांगत्य संभाषणे। सालोक्यं च। सालोक्यं च। चराचरात्मक। चराचरात्मक। तनुध्याने। तनुध्याने। We will join. चराचरात्मक तनुध्याने। चराचरात्मक तनुध्याने। भवानीपते। भवानीपते। Third line also no comma. सालोक्यं च चराचरात्मकतनुध्याने भवानीपते। सालोक्यञ्च चराचरात्मकतनुध्याने भवानीपते। सायुज्यं सायुज्यं मम मम सिद्धमत्र सिद्धमत्र भवति भवति स्वामिन् स्वामिन् कृतार्थोऽस्म्यहम्। कृतार्थोऽस्म्यहम्। Full line. सायुज्यं मम सिद्धमत्र भवति कॉमा स्वामिन् कृतार्थोऽस्म्यहम्। सायुज्यं मम सिद्धमत्र भवति स्वामिन् कृतार्थोऽस्म्यहम्। With tune. सारूप्यं तव पूजने शिव महादेवेति सङ्कीर्तने। सारूप्यं तव पूजने शिव महादेवेति सङ्कीर्तने। सामीप्यं शिव भक्तिधुर्यजनता साङ्गत्य सम्भाषणे। सामीप्यं शिवभक्तिधुर्यजनता साङ्गत्य सम्भाषणे। सालोक्यं च चराचरात्मकतनुध्याने भवानीपते। सालोक्यञ्च चराचरात्मकतनुध्याने भवानीपते। सायुज्यं मम सिद्धमत्र भवति। सायुज्यं मम सिद्धमत्र भवति। स्वामिन् कृतार्थोऽस्म्यहम्। स्वामिन् कृतार्थोऽस्म्यहम्। Full shloka. सारूप्यं तव पूजने शिव महादेवेति सङ्कीर्तने। सामीप्यं शिव भक्तिधुर्यजनता साङ्गत्य सम्भाषणे। सालोक्यं च चराचरात्मकतनुध्याने भवानीपते। सायुज्यं मम सिद्धमत्र भवति स्वामिन् कृतार्थोऽस्म्यहम्। 29th shloka. त्वत्पादाम्बुजम् त्वत्पादाम्बुजम् अर्चयामि अर्चयामि परमं परमं त्वां त्वां चिन्तयाम्यन्वहम्। चिन्तयाम्यन्वहम्। Full line. त्वत्पादाम्बुजम् अर्चयामि परमं कॉमा त्वां चिन्तयाम्यन्वहम्। त्वत्पादाम्बुजम् अर्चयामि परमं त्वां चिन्तयाम्यन्वहम्। त्वामीशं त्वामीशं शरणं व्रजामि शरणं व्रजामि वचसा वचसा त्वामेव त्वामेव याचे विभो। याचे विभो। Full line. त्वामीशं शरणं व्रजामि वचसा कॉमा त्वामेव याचे विभो। त्वामीशं शरणं व्रजामि वचसा त्वामेव याचे विभो। वीक्षां मे वीक्षां मे दिश दिश चाक्षुषीं चाक्षुषीं सकरुणां सकरुणां दिव्यैश्चिरं दिव्यैश्चिरं प्रार्थिताम्। प्रार्थिताम्। Full line. वीक्षां मे दिश चाक्षुषीं सकरुणां कॉमा दिव्यैश्चिरं प्रार्थिताम्। वीक्षां मे दिश चाक्षुषीं सकरुणां दिव्यैश्चिरं प्रार्थिताम्। शम्भो शम्भो लोकगुरो लोकगुरो मदीयमनसः मदीयमनसः सौख्योपदेशं सौख्योपदेशं कुरु। कुरु। Full line. शम्भो लोकगुरो मदीयमनसः कॉमा सौख्योपदेशं कुरु। शम्भो लोकगुरो मदीयमनसः सौख्योपदेशं कुरु. Which tune? त्वत्पादाम्बुजम् अर्चयामि परमम्. त्वत्पादाम्बुजम् अर्चयामि परमम्. त्वां चिन्तयाम्यन्वहम्. त्वां चिन्तयाम्यन्वहम्. त्वामीशं शरणं व्रजामि वचसा. त्वामीशं शरणं व्रजामि वचसा. त्वामेव याचे विभो. त्वामेव याचे विभो. वीक्षां मे दिश चाक्षुषीं सकरुणाम्. वीक्षां मे दिश चाक्षुषीं सकरुणाम्. दिव्यैश्चिरं प्रार्थिताम्. दिव्यैश्चिरं प्रार्थिताम्. शम्भो लोकगुरो मदीयमनसः. शम्भो लोकगुरो मदीयमनसः. सौख्योपदेशं कुरु. सौख्योपदेशं कुरु. Full shloka. त्वत्पादाम्बुजम् अर्चयामि परमम्, त्वां चिन्तयाम्यन्वहम्, त्वामीशं शरणं व्रजामि वचसा, त्वामेव याचे विभो. वीक्षां मे दिश चाक्षुषीं सकरुणाम्, दिव्यैश्चिरं प्रार्थिताम्. शम्भो लोकगुरो मदीयमनसः सौख्योपदेशं कुरु. 30th shloka. वस्त्रोद्धूतविधौ. वस्त्रोद्धूतविधौ. सहस्रकरता. सहस्रकरता. पुष्पार्चने. पुष्पार्चने. विष्णुता. विष्णुता. Full line. वस्त्रोद्धूतविधौ सहस्रकरता comma पुष्पार्चने विष्णुता. वस्त्रोद्धूतविधौ सहस्रकरता पुष्पार्चने विष्णुता. गन्धे. गन्धे. गन्धवहात्मतान्नपचने. गन्धवहात्मतान्नपचने. बर्हिर्मुखाध्यक्षता. बर्हिर्मुखाध्यक्षता. Full line. गन्धे गन्धवहात्मतान्नपचने comma बर्हिर्मुखाध्यक्षता. गन्धे गन्धवहात्मतान्नपचने बर्हिर्मुखाध्यक्षता. पात्रे. पात्रे. काञ्चनगर्भतास्ति. काञ्चनगर्भतास्ति. मयि चेत्. मयि चेत्. बालेन्दु. बालेन्दु. चूडामणे. चूडामणे. बालेन्दु चूडामणे. बालेन्दु चूडामणे. Full line. पात्रे काञ्चनगर्भतास्ति मयि चेत् comma बालेन्दुचूडामणे. पात्रे काञ्चनगर्भतास्ति मयि चेत् बालेन्दुचूडामणे. शुश्रूषां. शुश्रूषां. करवाणि ते. करवाणि ते. पशुपते. पशुपते. स्वामिन्. स्वामिन्. त्रिलोकी गुरो. त्रिलोकी गुरो. Full line. शुश्रूषां करवाणि ते पशुपते comma स्वामिन् त्रिलोकी गुरो. शुश्रूषां करवाणि ते पशुपते स्वामिन् त्रिलोकी गुरो. With tune. वस्त्रोद्धूतविधौ सहस्रकरता. वस्त्रोद्धूतविधौ सहस्रकरता। पुष्पार्चने विष्णुता। पुष्पार्चने विष्णुता। गन्धे गन्धवहात्मतान्नपचने। गन्धे गन्धवहात्मतान्नपचने। बर्हिर्मुखाध्यक्षता। बर्हिर्मुखाध्यक्षता। पात्रे काञ्चनगर्भतास्ति मयि चेत्। पात्रे काञ्चनगर्भतास्ति मयि चेत्। बालेन्दुचूडामणे। बालेन्दुचूडामणे। शुश्रूषां करवाणि ते पशुपते। शुश्रूषां करवाणि ते पशुपते। स्वामिन् त्रिलोकी गुरो। स्वामिन् त्रिलोकी गुरो। फुल् श्लोक। वस्त्रोद्धूतविधौ सहस्रकरता पुष्पार्चने विष्णुता। गन्धे गन्धवहात्मतान्नपचने बर्हिर्मुखाध्यक्षता। पात्रे काञ्चनगर्भतास्ति मयि चेत् बालेन्दुचूडामणे। शुश्रूषां करवाणि ते पशुपते स्वामिन् त्रिलोकी गुरो।